नमः संस्कृताय मित्राणि सम्प्रति वार्ताः श्रूयन्ताम्। द्वादशसहस्रकोटि रक्षा व्यवहारः नवदेहली। सोमवासरे रक्षाबंधन पर्व राष्ट्रं समाचरितम्। एतत् सन्दर्भे आदेशं 12,सहस्र कोटि रूप्यकाणाम् अधिक विक्रयणम् अखिल भारत वाणिज्य समूह निरीक्षाम् अकरोत्। विपणिषु रक्षाक्रयणाय सर्वत्र जनसम्मर्दः दृष्टः। जनाः उत्सव संभ्रमे वर्तन्ते। पूर्वं रक्षा विपण्यामपि चीनादेशस्य रक्षा पारम्यम् आसीत्। परं केभ्यश्चन वर्षेभ्यः परिस्थितिः भिन्नाः। चैनादेशे निर्मितस्य अपेक्षया स्थलीय रक्षाभ्यः इदानीं गौरवं प्राप्तम् अस्ति। श्रोतारः अग्रिमवार्तां पुनः शृणुमः। भारत श्रीलङ्कयोर्मध्ये नौसञ्चारः कोलंबो 41 वर्षानन्तरं भारत श्रीलङ्कयोर्मध्ये यात्रिणाम् आनुकूल्याय लघुनौसञ्चारसेवा आरब्धा। एतत् सञ्चरणं तमिळुनाडु प्रान्तस्य नागपत्तनतः श्रीलङ्कायाः जाफ्ना कंक सन्तुरै पर्यन्तं प्रचलति। शिवगंगा इति स्वायत्त नौसंस्था एतद् व्यवस्थां करोति। कंक सन्तुरे नौनिस्थानम् उन्नतस्तरं कर्तुं भारतं श्रीलङ्कादेशाय 82,700,कोट्यधिकं प्रादात्। अतएव सैवैषा समारम्भः। LTTE श्रीलङ्कयोः मध्यस्य युद्धानन्तरम् एतत् सञ्चरणं स्थगितम् आसीत्। विश्वं संस्कृत दिनाचरणं नवदेहले श्रावण पूर्णिमा दिनं संस्कृत दिनम् इति आचरितुं केन्द्र सर्वकारः अघोषयत्। अतः भारते विश्वस्य नैकराष्ट्रेषु संस्कृतभाषा सम्बन्धिनो नैके कार्यक्रमाः प्राचलन्। सर्वेभ्यः संस्कृतसप्ताहस्य शुभाशयाः। नृत्यशालायाः वार्षिकोत्सवः मैसूरुनगरी नाम सांस्कृतिक राजधानी इति च बहुप्रसिद्धा विद्यते। सन्ति अत्र अनेकाः सङ्गीतशालाः, नृत्यशालाः, नाट्यशालाश्च। तासु अन्यतमा इयं प्रशान्ति संस्थानाभिधाना या विनूतनतया प्रारब्धा मैसूरुनगर्यां बेंगलुरुनगर्यां च नृत्यबालिकाः पाठयन्ति। विदुषी हर्षिणी स्वयं पाठयन्ती नृत्यशालां चालयति। अस्याः शालायाः वार्षिकोत्सवः आगस्ट मासस्य 11 दिनाङ्के सम्पन्नः। अयं च वार्षिकोत्सवः मैसूरुनगर्यां विद्यमानायाः गान भारत्याः रमा गोविंद कला वेदिकायां समायोजितः आसीत्। नाट्य गुरु विद्वान् के संदेश भार्गवः कार्यक्रमम् उद्घाटयत्। मुख्यातिथि स्थानं समलंकृत्य संस्कृत पंडित डॉक्टर दीपक भट्टः सभाम् उद्दिश्य अभाषत। सभाध्यक्ष पीठे विराजिता मुक्त विश्वविद्यालयस्य प्राध्यापिका डॉक्टर ज्योतिः शंकर अध्यक्षं वचः अब्रवीत्। पश्चात् रात्रौ 8 पर्यन्तं विद्यार्थिनीभिः नृत्यं नाट्यं च प्रदर्शितम्। तत् ऊर्ध्वं छात्राभ्यः प्रमाणपत्राणि वितरणानि। ये जनाः नृत्याभिमानिनः संगीताभिमानिनः च सन्ति ते अवश्यं विदुष्याः हर्षिण्याः सम्पर्कं कुर्वन्तु। स्वपुत्रीणां गायनविद्यां नाट्यविद्यां च कारयित्वा नाट्यपरम्परां परिरक्षन्तु इति च प्रार्थ्यते। चरवाणी संख्या 9901028644। श्रोतारः अग्रे सरामः। सर्वेषु भारत दर्शनं भारते सर्वदर्शनं च। 88तमे स्वातन्त्र्योत्सवे प्रधानमन्त्रिणा मोदीवर्येण भारतम् उद्दिश्य कृतं भाषणं श्रुत्वा इदं विचारित रमणीयं संक्षिप्यते। सर्वेषु भारत दर्शनं भारते सर्वदर्शनं च आस्तां मोदीवर्यस्य साधयिष्यते। नान्तरेण स्वराज्यं विकसित भारतं समुदेति इति तत्त्वं चारु।
दौर्जन्य पीडिताः महिलाः रक्ष्यन्ते चेत् तासां पीडकाश्च यथा अपराधं दण्ड्य चेत् तदेव सौराज्यं नाम। उत्कोचकाः अर्थव्यवस्थाम् उत्पथं नयन्ति दारिद्र्यं वर्धयन्ति च अस्तेपि अतः तेपि दण्ड्याः अत एव अर्थशौचं वाञ्छिततमं मोदीवर्यः सर्वान् भारते पश्यति सर्वेषु भारतं पश्यति च विकसित भारत निर्माणे सर्वेषां नारीणां यूनां योधानां कृषिवलानां च साहाय्यं तेन याचितं भेदबुद्धे विकसित भारत निर्माणे बाधिका भवति अतः सा हेया इति सोऽभिप्रैत् तस्य दूरदृष्टेः जात्यतीतां नागरिक संहिताम् अपेक्षते बांग्लादेशस्य हिन्दवो रक्ष्यन्ताम् इति तस्याग्रह अवसर प्राप्त आसीत् तस्य भारतान्वेषणे दीर्घदर्शिता वरिवर्तिति इति प्रतिभाति एको देश एकं निर्वाचनम् इति उपक्रमः अर्थव्यवस्थाम् उत्तमीकर्तुम् आवश्यक इति तद्वचा सर्वैः श्रोतव्यमेव अपराधोत्कोचौ सार्वजनिकं जीवनं व्ययीकृतः विरूपयतश्च इति मोदीवर्यस्य आशयः स्वीकर्तव्य एव मोदीवर्यो भविष्यत् भारतस्य मार्गदर्शी भवतु इति आशास्महे श्रोतारः अग्रिमवार्तां पुनः शृण्मः विदेशीयानां संस्कृताभ्यासः संस्कृतं नाम दैवीवा एषा देवभाषा भारतवर्षे बहो कालात् पूर्वं जनैर्भाषा इति कविभिः पालिता नृपैर्लालिता च अस्याः साहित्यस्य महत्त्वं ज्ञात्वा बहवः वैदेशिकाः अपि अस्याः अध्ययने प्रवृत्ताः अष्टादशे शतमाने वाणिज्यार्थं भारतम् आगतवन्तः यूरोपीयाः अत्रैव क्वचित् क्वचित् राज्यानि निर्मान्ति स्म तदा सैनिकैः अधिकारिभिश्च साकं केचन विद्वांसोऽपि अत्र आगताः न्यायालयेषु व्यवहाराणां निर्णयाय धर्मशास्त्राणाम् अवलम्बनम् अनिवार्यम् इति ज्ञात्वा तैः संस्कृताध्ययनम् आरब्धम् अपि च ते स्वधर्मं भारतीयान् ग्राहयितुम् ऐच्छन्ति तत्र संस्कृतम् एव मुख्यं माध्यमं भविष्यति इति विदेशेषु तद् अध्ययनाय व्यवस्था कल्पिता प्रसिद्धेषु विश्वविद्यानिलयेषु संस्कृतपीठानि आरब्धानि तत्र इंग्लैंड देशस्य जर्मनी देशस्य च विदुषां कार्यं प्रशंसनीयं वर्तते मैक्स मूलर नामकः विद्वान् एकोनविंशे शतमाने सायण भाष्य सहितं सम्पूर्णं ऋग्वेदं प्राकाशयत् मोनियर विलियम्स नाम पंडितः भारतदेशम् आगत्य अत्रत्यानां पंडितानां साहाय्येन संस्कृताङ्ग्ल शब्दकोशम् अद्भुतं निर्माण जर्मनी देशे वेदानां विषये कृतं कार्यम् अनुपमम् एवं फ्रांस देशे रेणु प्रभृतयः विद्वांसः संस्कृताध्यापनम् आरभन्त विंशे शतमाने विश्वस्य नानादेशेषु विश्वविद्यानिलयाः संस्कृतभाषायाः भारतीयदर्शनानां च अध्ययनाय संस्कृतविभागं प्रारभन्त अद्य अमेरिकादेशे विंशत्यधिकेषु विश्वविद्यानिलयेषु संस्कृतप्राध्यापकाः कार्यं कुर्वन्ति अनेकेषु शास्त्रेषु ते परिणता जॉर्ज कार्डोना इति प्रसिद्धः पंडितः वैयाकरणमूर्धन्यः एवं कनाडा देशेपि टोरांटो प्रभृतिषु विश्वविद्यालयेषु संस्कृताध्ययनं प्रवर्तते ऑस्ट्रेलिया देशेपि द्वित्रेषु स्थलेषु संस्कृताध्ययनम् अस्ति रष्या देशस्य मास्को विश्वविद्यालये इस्रेल देशस्य जेरूशलेम विश्वविद्यानिलये च संस्कृतपण्डिताः अध्यापयन्ति चतुर्भ्यो वर्षेभ्यः पूर्वं विश्व संस्कृत सम्मेलनं जापान देशस्य क्योटो नगरे सम्पन्नम् एवं संस्कृतं विश्वव्यापकम् इति वक्तुं शक्यते वैदेशिकाः संस्कृतं किमर्थम् अधीयते इति प्रश्नः प्रथमः तावत् धर्माणां तौलनिकम् अध्ययनं तेषां दृष्टेः हिंदू धर्मस्य अध्ययनं संस्कृत ज्ञानं विना दृढं न भवति अनेन कारणेन केचन संस्कृताध्ययनं कुर्वन्ति अपरेषां भाषा विज्ञाने कुतूहलम् संस्कृतं प्राचीन भाषा तस्याः सम्बन्धः लैटिन भाषया ग्रीक भाषया च वर्तते अतः संस्कृताध्ययनं भाषा विज्ञानस्य उपकारकम् इति केचन अधीयते अपि च प्राचीन भारतीयानां वैज्ञानिकम् आविष्करणं कथं जातम् इति कुतूहलेन गणितशास्त्रस्य खगोलशास्त्रस्य लोहशास्त्रस्य च वैज्ञानिकाः केचन संस्कृतम् अधीयते इत्थं विदेशेषु अद्यापि संस्कृतविद्या विद्योतते इति वक्तुं शक्यते।
प्रिय संस्कृत मित्राणि सम्प्रति वार्ताः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। नमः संस्कृताय।